श्री गुरुभ्यो नमः श्रीमात्रे नमः शुक्लांबरदनं विष्णु शशिवर्णं चतुर्भुजं वसन्नवदनं त्याहे सर्वविघ्नोपशान्तये गुरुअष्टकं शरीरं सुरूपं तथा कलत्रं यशश्चारुचित्रं जडं मेरुतुल्यं गुरोरङ्घ्रिपद्महि मनश्येनलत्नं ततत्किं कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं पाण्डवा सर्वमेतात्रिजान्तं गुरोरङ्घ्रिपद्महि मनश्येनलत्नं ततत्किं षडङ्गादि वेदों केशास्त्र विद्या कवित्वाति गत्यं सुभद्रं करोति गुरोरङ्गिरि पद्महि मनश्येन लत्नं ततत्किं वदेशेषु मान्यः स्वदेशेषु धन्यः सदा सारमिद्देषु मत्तोणचान्यः गुरोरङ्घ्रिपद्महि मनश्येन लत्नं ततत्किं क्षमामण्डले भूपभूपालविन्दै सदा सेवितं यस्य पातालविन्दं गुरोरङ्घ्रिपद्महि मनश्येन लत्नं ततत्किं यशो देवदं दीक्षुदान प्रसाद जगत्वस्तु सर्वं करेय प्रसाद गुरोरङ्घ्रिपद्महि मनश्येन लग्न ततत्किं लभोगेन योगेन वा वाजिराजौ नकानामुखेनैव विद्येषु चित्तं गुरोरङ्घ्रिपद्महि मनश्येन लग्न ततत्किं अरण्येय वा स्वस्य येन कार्ये अरण्ये मनो वर्तते मे मनर्गे गुरोरङ्घ्रिपद्महि मनश्येन लत्नं ततत्किं स्वस्ति।